ओम नमो विष्णवे प्रभा विष्णवे श्री वैशंपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिर शान्तनवं पुनरेवाभ्य भाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वा प्येकं परायणं स्तुवन्तः कमर्चन्त प्राप्नु युर्मानवा शुभं को धर्म सर्व धर्माणां भवत परमो मतः किं जपन् मुच्यते जन्तुर्जन्म संसार बन्धनात्। श्री भीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुष सततो तितः तमेव चार्च यन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् मत्स्यंश्च यजमानस्त मेवच अनादि निधनं विष्णुं सर्वलोक महेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्व दुःखातिगो भवेत्।